नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायस्य 44तमः श्लोकः अहमत्र पठामि। यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। अथ श्लोकस्य अस्य पदच्छेदः। यावान् अर्थः उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। श्लोकस्य अस्य अन्वयः। सर्वतः सम्प्लुतोदके उदपाने यावान् अर्थः विजानतः ब्राह्मणस्य सर्वेषु वेदेषु तावान्। अथ श्लोकस्य सारांशश्च। अस्मिन् श्लोके वेदस्य कर्मकाण्डमेव इह भगवान् कृष्णः परामर्शति। काम्यकर्मणां फलं तात्कालिकम् अपूर्णं च, आत्मानुभूतिः शाश्वतं सम्पूर्णफलं च ददाति। यदि जले सर्वत्र पूरिते सति वामीकूपतडागादीनि तावत् प्रयोजनं कुर्वन्ति, ईदृशरीत्या कर्मफलं ब्रह्मज्ञानिनः वेदेभ्यः अपि लभते। धन्यवादः।